ॐ नमो भगवते वासुदेवाय। अथाष्टमोऽध्यायः। मैत्रेय उवाच सत्सेवनीयो बत पूरुवंशो यल्लोकपालो भगवत्प्रधानः बभूविथेहाजितकीर्तिमालां पदे पदे नूतनयस्य भीक्ष्णं सोऽहं नृणां क्षुल्लसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः आसीनमुर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्ठसत्त्वं विवित्सवस्तत्त्वमतः परस्य कुमारमुख्या मुनयोऽन्वपृच्छन् स्वमेव धिस्न्यं बहुमानयन्तं यं वासुदेवाभिधमामनन्ति प्रत्यग्धृताक्षाम्बुजकोसमीस दुन्मीलयन्तं विबुधोदयाय स्वरधुन्युदार्द्रैः स्वजटाकलापैः रूपस्पृशन्तश्चरणोपधानं पद्मं यदर्चन्त्यहिराजकन्याः सप्रेमनाना बलिभिर्वरार्थाः मुहुर्गृह्णन्तो वचसानुरागस्खलत्पदेनास्य कृतानि तज्ज्ञाः किरीटसाहस्रमणिप्रवेक प्रद्योतितोद्यामफनासहस्रं प्रोक्तं किलैतद्भगवत्तमेन निवृत्तिधर्माभिरताय तेन सनत्कुमाराय स चाह पृष्टः साङ्ख्यायनायाङ्गधृतव्रताय साङ्ख्यायनः पारमहंस्य मुख्यो विवक्षमानो भगवद्विभूतिः जगादसोऽस्मद्गुरवेन्विताय पराशरायाथ बृहस्पतेश्च प्रोवाच मह्यं सदयालुरुक्तो मुनिः पुलस्त्येन पुराणमाद्यं सोऽहं तवैतत् कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय उदाप्लुतं विश्वमिदं तदासीद् यन्निद्रयामीलितदृङ्न्यमीलयत् अहीन्द्रतल्पे धिषयान एकः कृतक्षणः स्वात्मरतौ निरीहः सोऽन्तः शरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयानः उवास तस्मिन् सलिले पदे स्वे यथा नलो दारुनिरुद्धवीर्यः चतुर्युगानां च सहस्रमप्सु स्वपन् स्वयोदीरितया स्वशक्त्या कालाख्यया साधितकर्मतन्त्रो लोकानपीतान् ददृशे स्वदेहे तस्यार्थसूक्ष्माभिनिविष्टदृष्टे रन्तर्गतोऽर्थो रजसा तनीयान् गुणेन कालानुगतेन विद्धः सोऽस्यंस्तदा भिद्यतनाभिदेशात् स पद्मकोशः सहसोदतिष्ठत् कालेन कर्म प्रतिबोधनेन स्वरोचषा तत्सलिलं विशालं विद्योतयन्नर्क इवात्मयोनिः तल्लोकपद्मं स उ एव विष्णुः प्राविविशत् सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विधाता स्वयं भुवं यन्स्म वदन्ति सोऽभूत् तस्यां स चाम्भोरुहकर्णिकायामवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि विवृत्तनेत्रश्चत्वारि लेभेनुदिशं मुखानि तस्माद्युगान्तस्व सनावघूर्न जलोर्मिचक्रात् सलिलाद्विरूढम् उपाश्रितः कञ्जमुलोकतत्त्वं नात्मानमद्धा विददादिदेवः क एष योऽसावहमब्जपृष्ठ एतत् कुतो वाब्जमनन्यदप्सु अस्ति ह्यधस्तादिह किञ्चनैत दधिष्ठितं यत्र सतानुभाव्यं स इत्थमुद्वेक्ष्य तदब्जनाल नाडीभिरन्तर्जलमाविवेश
नार्वाग्गतस्तत्खरनालनाल नाभिं विचिन्वंस्तदविन्दताजः तमस्य पारे विदुरात्मसर्गं विचिन्वतो भूत्सु महान् स्त्रिनेभिः यो देहभाजां भयमीरयानः परिच्छिनोत्यायुरजस्य हेतिः ततो निवृत्तो प्रतिलब्धकामः स्वाधिष्ण्यमासाद्य पुनः स देवः स नैर्जितश्वासनिवृत्तचित्तो न्यसेददारूढसमाधियोगः कालेन सोजः पुरुषायुषाभिः प्रवृत्तयोगेन विरूढबोधः स्वयं तदन्तर्हृदये वभात मपश्यतापश्यत यन्न पूर्वं मृणालगौरायतशेषभोग पर्यङ्क एकं पुरुषं शयानं फनातपत्रायुतमूर्धरत्न द्योभिर्हतध्वान्तयुगान्ततो ये प्रेक्षां क्षिपन्तं हरितोपलाद्रेः सन्ध्याभ्रनीवेरुरुक्ममूर्ध्नः रत्नो दधारौषधिसौमनस्य वनस्रजो वेणुभुजाङ्घ्रिपाङ्घ्रेः आयामतो विस्तरतः श्वमान देहेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणांशुकानां कृतश्रियापाश्रितवेषदेहं पुंसां स्वकामाय विविक्तमार्गैरभ्यर्चतां कामदुघाङ्घ्रिपद्मं प्रदर्शयन्तं कृपया नखेन्दो मयूखभिन्नाङ्गुलिचारुपत्रं मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन सोनायितेनाधरबिम्बभाषा प्रत्यर्हयन्तं सुनसेन शुभ्रा कदम्बकिञ्जल्कपिशङ्गवाससा स्वलङ्कृतं मेखलया नितम्बे हारेण चानन्तधनेन वत्स श्रेवत्सवक्षः स्थलवल्लभेन परार्ध्यकेयूरमणिप्रवेक पर्यस्तदोर्दण्डसहस्रशाखम् अव्यक्तमूलं भुवनाङ्घ्रिपेन्द्र महीन्द्रभोगैरधिवीतवल्शं चराचरौको भगवन्महीध्र महीन्द्रबन्धुं सलिलोपगूढं किरीटसाहस्रहिरण्यशृङ्ग माविर्भवत्कौस्तुभरत्नगर्भं निवेतमाम्नाय मधुव्रतश्रिया स्वकीर्तिमय्यावनमालया हरिं सूर्येन्दुवायवग्न्यगमं त्रिधामभिः परिक्रमत्प्राधनिकैर्दुरासदं तर्ह्येव तन्नाभिसरः सरोज मात्मानमम्भः स्वसनं वियच्च ददर्श देवो जगतो विधाता नातः परं लोकविसर्गदृष्टिः सकर्मबीजं रजसोपरक्तः प्रजाः सृक्षन्नियदेव दृष्ट्वा अस्तौद्विसर्गाभिमुखस्तमीड्य मव्यक्तवर्त्मन्यभिवेशितात्मा ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धेष्टमोऽध्यायः। श्रीकृष्णार्पणमस्तु।